ऐतरेयोपनिषत् तृतीयोऽध्यायः प्रथमः खण्डः। ॐ कोऽयमात्मेति वयं कोऽयमात्मेति वयं कोऽयमात्मेति वयम् उपास्महे कतरः स आत्मा उपास्महे कतरः स आत्मा उपास्महे कतरः स आत्मा येन वा आपश्यति येन वा आशृणोति येन वा आपश्यति येन वा आशृणोति येन वा आगन्धानाजिघ्रति येन वा आवाचं व्याकरोति येन वा आगन्धानाजिघ्रति येन वा आवाचं व्याकरोति येन वा आस्वादुचास्वादु च विजानाति येन वा आस्वादुचास्वादु च विजानाति येन वा आस्वादुचास्वादु च विजानाति। ॐ कोऽयमात्मेति वयम् उपास्महे कतरः स आत्मा येन वा आपश्यति येन वा आशृणोति येन वा आगन्धानाजिघ्रति येन वा आवाचं व्याकरोति येन वा आस्वादुचास्वादु च विजानाति। यदेतद्धृदयं मनश्चैतत् यदेतद्धृदयं मनश्चैतत् यदेतद्धृदयं मनश्चैतत् संज्ञानमाज्ञानं विज्ञानं संज्ञानमाज्ञानं विज्ञानं संज्ञानमाज्ञानं विज्ञानं प्रज्ञानं मेधा दृष्टिर्घृतिर् प्रज्ञानं मेधा दृष्टिर्घृतिर् प्रज्ञानं मेधा दृष्टिर्घृतिर् मतिर्मनीषा ज्योतिस्मृतिः मतिर्मनीषा ज्योतिस्मृतिः मतिर्मनीषा ज्योतिस्मृतिः संकल्पक्रतुरसुकामो वश इति संकल्पक्रतुरसुकामो वश इति संकल्पक्रतुरसुकामो वश इति सर्वाण्येवैतानि प्रज्ञानस्य सर्वाण्येवैतानि प्रज्ञानस्य सर्वाण्येवैतानि प्रज्ञानस्य नामधेयानि भवन्ति नामधेयानि भवन्ति नामधेयानि भवन्ति। यदेतद्धृदयं मनश्चैतत् संज्ञानमाज्ञानं विज्ञानं प्रज्ञानं मेधा दृष्टिर्घृतिर्मनीषा ज्योतिस्मृतिः संकल्पक्रतुरसुकामो वश इति सर्वाण्येवैतानि प्रज्ञानस्य नामधेयानि भवन्ति। एष ब्रह्मैष इन्द्र एष प्रजापतिर् एष ब्रह्मैष इन्द्र एष प्रजापतिर् एष ब्रह्मैष इन्द्र एष प्रजापतिर् एते सर्वे देवा इमानि च एते सर्वे देवा इमानि च एते सर्वे देवा इमानि च पञ्चमहाभूतानि पृथिवी पञ्चमहाभूतानि पृथिवी पञ्चमहाभूतानि पृथिवी
वायुराकाश आपो वायुराकाश आपो वायुराकाश आपो ज्योतिंषीत्येतानीमानि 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 चक्षुद्रमिश्राणीव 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 बीजानीतराणि चेतराणि बीजानीतराणि चेतराणि बीजानीतराणि चेतराणि चाण्डजानि च जारुजानि च चाण्डजानि च जारुजानि च चाण्डजानि च जारुजानि च स्वेदजानि चोद्भिज्जानि स्वेदजानि चोद्भिज्जानि स्वेदजानि चोद्भिज्जानि चाश्वागावः पुरुषा हस्तिनो चाश्वागावः पुरुषा हस्तिनो चाश्वागावः पुरुषा हस्तिनो यत्किञ्चेदं प्राणिजङ्गमं यत्किञ्चेदं प्राणिजङ्गमं यत्किञ्चेदं प्राणिजङ्गमं चपतत्रिच यच्च चपतत्रिच यच्च चपतत्रिच यच्च स्थावरं सर्वं तत्प्रज्ञानेत्रं स्थावरं सर्वं तत्प्रज्ञानेत्रं स्थावरं सर्वं तत्प्रज्ञानेत्रं प्रज्ञाने प्रतिष्ठितं प्रज्ञाने प्रतिष्ठितं प्रज्ञाने प्रतिष्ठितं प्रज्ञाने एत्रो लोकः प्रज्ञा प्रज्ञाने एत्रो लोकः प्रज्ञा प्रज्ञाने एत्रो लोकः प्रज्ञा प्रतिष्ठिता प्रज्ञा आनं ब्रह्म प्रतिष्ठिता प्रज्ञा आनं ब्रह्म प्रतिष्ठिता प्रज्ञा आनं ब्रह्म एष ब्रह्मैष इन्द्र एष प्रजापतिर्एते सर्वे देवा इमानि च पञ्चमहाभूतानि पृथिवी वायुराकाश आपो ज्योतिंषीत्येतानीमानि च क्षुद्रमिश्राणीव बीजानीतराणि चेतराणि चाण्डजानि च जारुजानि च स्वेदजानि चोद्भिज्जानि च अश्वागावः पुरुषा हस्तिनो यत्किञ्चेदं प्राणिजङ्गमं च पतत्रि च यच्च स्थावरं सर्वं तत्प्रज्ञानेत्रं प्रज्ञाने प्रतिष्ठितं प्रज्ञाने एत्रो लोकः प्रज्ञा प्रतिष्ठिता प्रज्ञा आनं ब्रह्म स एतेन प्रज्ञेनात्मनास्माल्लोका स एतेन प्रज्ञेनात्मनास्माल्लोका स एतेन प्रज्ञेनात्मनास्माल्लोका दुत्क्रम्यामुष्मिन् स्वर्गे लोके दुत्क्रम्यामुष्मिन् स्वर्गे लोके दुत्क्रम्यामुष्मिन् स्वर्गे लोके सर्वान् कामानाप्त्वा सर्वान् कामानाप्त्वा सर्वान् कामानाप्त्वा अमृतः समभवत् समभवदित्येवम्
समभवदित्योम् अमृतः समभवत् समभवदित्योम् अमृतः समभवत् समभवदित्योम् ॐ वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविरावीर्म एधि वेदस्य मआणीस्थः श्रुतं मे मा प्रहासीरणेनाधीतेनाहोरात्राणि सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् अवतु वक्तारम् ॐ शान्तिः शान्तिः शान्तिः।